नमस्तस्ये श्रीगुरुभ्यो नमः। अहं निरञ्जन कुमार झा, बिहारप्रान्तवास्तव्यः, झारखण्डप्रान्तस्य विनोबा भावे विश्वविद्यालयस्य देवघरनगरस्थ बालानन्दमहाविद्यालयतः अहं शास्त्री इति उपाधिं प्राप्तवान्। अनन्तरं बिहारप्रान्तस्य दरभङ्गानगरस्थ कामेश्वर सिंह दरभङ्गा संस्कृतविश्वविद्यालयतः आचार्य इति उपाधिं प्राप्तवान्। अस्मिन्नेव क्रमे इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालयतः एम.ए. संस्कृतम् इति उपाधिं प्राप्तवान्। उभयोः आधुनिक पारम्परिकयोः मध्ये मया JRF द्वयमपि प्राप्तं। सम्प्रति तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य साहित्य संस्कृत संकायस्य साहित्य विभागे साहित्य संस्कृत संकायाध्यक्षाणां गुरुवर्याणां प्रोफेसर सत्यनारायण आचार्य महाशयानां मार्गदर्शने स्वातन्त्र्योत्तरम् अलङ्कारशास्त्रम् एकम् अध्ययनम् इति विषयम् अधिकृत्य शोधकार्ये संलग्नोऽस्मि। सम्प्रति परम्पराप्राप्तं ध्वनिसिद्धान्तं स्वीयाभिः वचोभिः उपस्थाप्यते। अखिलस्य वाङ्मयस्य मूलभूतानि तत्त्वानि यथा पदवाक्यप्रमाणशास्त्राणि भवन्ति तथैव अलङ्कारशास्त्रस्यापि मूलं ध्वनितत्त्वमस्ति इत्यत्र नास्ति लेशमात्रोऽपि संशयः। ध्वनि इति शब्दश्रवणमात्रेणैव इयमाकाङ्क्षा भवति यत् कोऽयं ध्वनिः इति, किमस्य स्वरूपम्, अस्य कति भेदाः सम्भवन्ति इति आकाङ्क्षायां ध्वनेः क्षेत्रं बहुव्यापकं वर्तते। प्रथमे हि विद्वांसः वैयाकरणाः एवं च सर्वं शब्दमयं जगत् इति प्रत्यक्षप्रमाणमपि वर्तते। पदशास्त्रे सर्वादौ ध्वनितत्त्वस्य चर्चा कृता वर्तते। पूर्ववर्णानुभवजनित संस्कार सहकृत अन्त्यवर्णश्रवणेन स्फुटः भिद्यते। स्फुटति अर्थः यस्मात् स स्फुटः। अतः पदशास्त्रे प्रधानभूत स्फोट रूप व्यञ्जक शब्दस्य कृते ध्वनिति व्यवहारः आचार्यैः कृतः। प्रमाणशास्त्रे ध्वन्यात्मक वर्णात्मकश्चेति भेदद्वयं ध्वनिति तत्त्वस्य वर्णितम्। वाक्यशास्त्रे अर्थात मीमांसा न्याये कुत्रापि ध्वनितत्त्वस्य साक्षात् चर्चा न कृता वर्तते, किन्तु साहित्यशास्त्रम् अलङ्कारशास्त्रं काव्यशास्त्रं वा वाक्यशास्त्रानुगुणमेव अस्ति। अतः अस्माकम् अलङ्कारशास्त्रे ध्वनितत्त्वस्य बृहत् चर्चा कृता वर्तते। पुनः प्रश्नः प्रजायते यत् शास्त्रान्तरेषु सर्वत्र ध्वनितत्त्वस्य स्वरूपादीनां विवेचनं वर्तते चेत् अस्माकं शास्त्रे किमर्थं प्रतिपादनाकाङ्क्षा, किं तत्र कारणं चेत् अस्माकं शास्त्रे ध्वनितत्त्वं सर्वथा भिन्नं वर्तते। शास्त्रान्तरेषु केवलं शब्दस्य कृते एव ध्वनितत्त्वस्य व्यवहारः, किन्तु अस्माकं शास्त्रे शब्दार्थयुगलस्य कृते ध्वनितत्त्वस्य व्यवहारः सम्भवति। उक्तं च मम मठेन बुधैवैयाकरणैः प्रधानभूत स्फोटरूप व्यङ्ग्यव्यञ्जकस्य शब्दस्य ध्वनिरिति व्यवहारः कृतः। ततस्तन्मतानुसारेऽपि अन्यैरपि नगभावितवाच्यव्यङ्ग्यव्यञ्जनक्षमस्य शब्दार्थयुगलस्य उदाहरणं तत्र तेन प्रतिपादितं निःशेषचूच्चन्दनम् इत्यादि। इतोपि शास्त्रान्तरेषु केवलं शब्दः एव व्यञ्जकः, अस्माकं शास्त्रे अर्थोऽपि व्यञ्जकः भवति। अतः अस्माकं शास्त्रे आर्थिव्यञ्जनायाः अपि कल्पना आचार्यैः कृता। उक्तं च मम मठेन सर्वेषां प्रायशः अर्थानां व्यञ्जकत्वम् अपि इष्यते। इतोपि तत्र महान् विशेषः वर्तते यत् अस्माकं शास्त्रे ध्वनितत्त्वं काव्यस्य आत्मतत्त्वरूपेण व्यवस्थितं, यद् वर्णनम् अन्येषु शास्त्रेषु न सम्भवति। अतः आनन्दवर्धनेन स्वकीये ग्रन्थे ध्वन्यालोके यः ग्रन्थः साहित्यशास्त्रस्य प्राणभूतः ध्वनिसिद्धान्तप्रतिपादकश्च वर्तते, तस्मिन् ग्रन्थे
ध्वनेः आत्मस्वरूपस्य वर्णनं कृतम्। ग्रन्थेऽस्मिन् चत्वारो द्योताः सन्ति। तत्र प्रथमे ध्वनेः स्वरूपं, द्वितीये व्यङ्ग्यमुखेन ध्वनेः वर्णनं, तृतीये व्यञ्जकमुखेन ध्वनेः प्रतिपादनं, चतुर्थे ध्वनेः प्रासङ्गिकता च वर्णिता। काव्यस्यात्मा ध्वनिरिति बुधे यः समाम्नात् पूर्वस्तस्याभावं जगदुरपरे भक्तमाहुस्तमन्ये केचित् वाचां स्थितमभिषये तत्त्वमूचुस्तदीयं तेन ब्रूमः सहृदयमनः प्रीतये तत्स्वरूपम् इति आनन्दवर्धनेन सर्वप्रथमा कारिका ग्रन्थे अस्मिन् प्रदर्शिता। अस्यां कारिकायाम् आनन्दवर्धनः मुक्तकण्ठेन उद्घोषयति यत् काव्यस्यात्मा ध्वनिः। अनन्तरम् अस्यामेव कारिकायां ध्वनिविरोधिनां चर्चा अपि आनन्दवर्धनेन कृता। तेषु प्रथमः अभाववादी। अभाववादिनां मते त्रयः विकल्पाः सम्भवन्ति। प्रथमः प्रसिद्धप्रस्थानवित्तिदेकिनः किमपि तत्त्वं नास्ति, अतः नास्ति ध्वनिः। द्वितीयः, यदि सम्भवः स्यात् चेत् तस्य अन्तर्भावः उक्तेषु चारुतत्त्वेषु अर्थात् शब्दगत चारुतत्त्वं यदस्ति शब्दालङ्कारः, अर्थगत चारुतत्त्वं यदस्ति अर्थालङ्कारः, शब्दार्थोभयालङ्कारः, रीति वृत्ति इत्यादिषु तत्र अन्तर्भावः भवति। एवं च अन्यः वदति ध्वनिः प्रमादमात्रम् अस्ति, अन्यत् किमपि नास्ति। भक्तवादिनां मते प्रथमं मतं वर्तते भक्तिः एव ध्वनेः लक्षणम्, अर्थात् भक्तिश्चेति ध्वनिर्लक्षणम्। द्वितीयं भक्तिश्चेति ध्वनेः तादरूप्यम्। तृतीयं भक्तिः ध्वनेः उपलक्षणम्। अनन्तरम् अनिर्वचनीयतावादिनां मतमस्ति। अस्य मते ध्वनेः निर्वचनम् अस्माभिः न कर्तुं शक्यते। एतेषां सर्वेषां विप्रतिपत्तीनां खण्डनम् आचार्यैः प्रथमोद्योतस्य अन्ते कृतम्। अनन्तरम् आनन्दवर्धनः वदति यो अर्थः सहृदयश्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्यप्रतीयमानाख्यो तस्य भेदो उभौ स्मृतौ। अत्र शङ्का जायते यत् एकस्य शब्दात् शरीरमयस्य काव्यस्य आत्मा द्वयं कथं भवति चेत् शङ्का न करणीया। यथा सोपानम् आरुह्य एव अस्माभिः भवनस्य आरोहणं कर्तुं शक्यते, तथैव वाच्य एवं व्यङ्ग्य उभयोः प्राधान्यं वर्तते, किन्तु वाच्यरूप सोपानम् आरुह्य एव व्यङ्ग्यरूप भवनस्य दर्शनम् आरोहणम् अस्माभिः कर्तुं शक्यते। यत्र वाच्यापेक्षया व्यङ्ग्यस्य प्राधान्यं भवति तत्र भवति ध्वनिः, यत्र अप्राधान्यं भवति तत्र न भवति ध्वनिः। तत्र गुणीभूतव्यङ्ग्य इत्यादि काव्यं तत्र भवति। अतः अनन्तरं सः वाच्यस्य स्वरूपं प्रतिपादयति। तत्र वाच्यः प्रसिद्धो यः प्रकारे उपमादिभिः बहुधा व्याकृतः सोऽन्ये ततो न इह प्रतन्यते, केवलम् अनुद्यते पुनर्यथोपयोगम्। अर्थात् वाच्यविषये बहुभिः आचार्यैः बहवः उक्ताः, अतः मया अत्र न निरूप्यते इति आनन्दवर्धनेन उक्तम्। अनन्तरं प्रतीयमानस्य स्वरूपं सः प्रतिपादयति, कथयति प्रतीयमानं पुनः अन्यदेव वस्तुस्तु अस्ति वाणीषु महाकवीनां यत्तत् प्रसिद्धाव्यवातिरिक्तं विभाति लावण्यविभाङ्गनासु। अर्थात् प्रतीयमानम् अन्यत् विलक्षणम् अलौकिकं लोकोत्तरं वस्तुतत्त्वमस्ति महाकवीनां वाणीषु। दृष्टान्तं ददाति, अङ्गनानाम् अङ्गेषु यत् सौन्दर्यातिरिक्तं लावण्यं तत्त्वं भवति तत्सदृशमेव प्रतीयमानतत्त्वम्। अस्यामेव कारिकायाम् आनन्दवर्धनेन ध्वनेः त्रिधा विभाजनं प्रदर्शितं। वस्तुध्वनिः, अलङ्कारध्वनिः, सद्ध्वनिश्चेति। तत्र भ्रमः उत्पद्यते, कोऽयं ध्वनिः काव्यस्यात्मा चेत् अग्रे कथयति काव्यस्यात्मा स एवर्थस्तथा चादि कवे पुरा कोञ्च द्वन्द्ववियोगोत्थः शोकः श्लोकत्वम् आगतः। अर्थात् महाकवि वाल्मीकेः चेतसि यः शोकः आसीत् सः शोकः एव
करुणरसरूपतां प्राप्य तस्मिन् समये उद्भूतः। अतः सदा सर्वदा रसध्वनि एव काव्यस्य आत्मा भवति। पुनः सः वदति किं सर्वेपि शब्दाः रसाभिव्यञ्जकाः भवितुं शक्नोति वा चेत् न। उक्तं स्वार्थस्तद्व्यक्ति सामर्थ्ययोगी शब्दश्च कश्चन यत्नतः प्रत्यभिज्ञेयौ तौ शब्दार्थौ महाकवे। अर्थात सर्वेपि शब्दाः ध्वनेः विव्यञ्जकाः न भवितुं शक्नोति एवं च वाच्यवाचक मात्र निर्वचनेन कवित्वपदलाभः न सम्भवति। अतः कवीनां कृते अयम् उपदेशः वर्तते यत् व्यङ्ग्यव्यञ्जक शब्दस्य अन्वेषणं निश्चयेन कर्तव्यम्। किं व्यङ्ग्यार्थविव्यञ्जने सर्वेषाम् अवगमनं भवति इति चेत् न। वदति शब्दार्थ शासन ज्ञान मात्रेणैव न वेद्यते, वेद्यते स तु काव्यार्थ तत्त्वज्ञैरेव केवलम्। अर्थात् स च ध्वनिः सहृदय जन संवेद्यः एव वर्तते। जनसामान्यं यदस्ति तस्य कृते तस्य बोधः न सम्भवति। यदि वाच्यः एवं च व्यङ्ग्यः उभयोः प्राधान्यं भवति तत्र वाच्यस्य का भूमिका वर्तते चेत् सः वदति वाच्यः ध्वनेः उपायभूतः। आलोकार्थी यथा दीपशिखायां यत्वान् जनः तदुपायतया तदुदर्थे वाच्ये तदार्जुतः। यथा प्रकाशं कोऽपि इच्छति चेत् दीपं प्रति आदरं प्रकटयति तथैव व्यङ्ग्यार्थं कोऽपि इच्छति चेत् सः आदौ वाच्यं प्रति आदरं प्रकटयति एव। तर्हि वाच्यार्थपूर्विका यदि व्यङ्ग्यार्थस्य प्रतीतिः स्यात् चेत् वाच्यार्थस्य प्रतीतिः अस्माभिः किमर्थं न कर्तुं शक्यते चेत् वदति स्वसामर्थ्यवशेनैव वाक्यार्थं प्रथयन्नपि यथा व्यापारनिष्पत्तौ पदार्थो न विभाव्यते तद्वत् सुचिकित्सां सोऽर्थो वाच्यार्थविमुखात्मनां भूतो तत्त्वार्थदर्शिन्यां हृत्येव भासते। अर्थात् योगिता आकांक्षा सन्निधि संसर्गेण वाक्यार्थस्य प्रतीतिः अनन्तरं यथा पदार्थस्य प्रतीतिः न भवति तथैव व्यङ्ग्यार्थस्य प्रतीतिरनन्तरं वाच्यार्थस्य प्रतीतिः अस्माभिः नैव कर्तुं शक्यते। अनन्तरं सः ध्वनिः स्वरूपं प्रतिपादयति। यत्रार्थः शब्दो वा तमर्थम् उपसर्जनीकृत स्वार्थो व्यङ्क्तः काव्यविशेषः स ध्वनिरिति सूडिभिः कथितः। अर्थात् यत्र शब्दः स्वमर्थम् अर्थः स्वात्मानं गुणीकृत्य अर्थान्तरं व्यनक्ति प्रकटयति, अलौकिकम् अर्थं विलक्षणम् अर्थम् अभिव्यञ्जयति तत्र भवति तस्य नाम भवति ध्वनिः। स काव्यविशेषः ध्वनिः। अभिनवगुप्तपादाचार्येण ध्वन्यालोकलोचने ध्वनिः इत्यस्य पञ्चधा व्युत्पत्तयः प्रदर्शिताः। तत्र प्रथमः ध्वनति इति ध्वनिः वाचके शब्दे, ध्वनति इति ध्वनिः वाच्ये अर्थे, ध्वन्यते इति ध्वनिः व्यङ्ग्यार्थः, ध्वननं ध्वनिः इति व्यञ्जनाव्यापारः, ध्वन्यते अस्मिन् इति ध्वनिः इति काव्यम्। अत्र यत् काव्यं वर्तते ध्वन्यते अस्मिन् इति ध्वनिः तत् काव्यमेव ध्वनि इति नाम्ना अभिधीयते। अत्र एवं च अस्यैव पंडितराज जगन्नाथ मते उत्तम काव्यं, मम्मट मते उत्तम काव्यं, विश्वनाथ मते उत्तम काव्यं च अभिधेयं वर्तते। अनन्तरम् अस्यामेव कारिकायां व्याख्यायाम् आचार्यभावादिना मठस्य खण्डनं कृतं। तथा च अनन्तरं भक्तवादस्य तत्र खण्डनं करोति। भक्तवादस्य प्रथमः तत्र वर्तते भक्तिश्चेति ध्वनेः तादृप्यम्, अर्थात् वदति आचार्यः भक्त्या विवर्तिनैकत्वं रूपभेदात् अयं ध्वनिः। अनन्तरं भक्तिश्चेति ध्वनिलक्षणं चेत् अतिव्याप्तिरथा व्याप्तिर्न चासु लक्ष्यते तया वाचकत्वाश्रयेणैव गुणविति व्यवस्थिता व्यञ्जकत्वैक मूलस्य ध्वनिस्यात् लक्षणं कथम् अनेन ध्वनिभक्तिश्चेति ध्वनिलक्षणम् इति मतस्य खण्डनम् आचार्यैः कृतम्। अनन्तरं भक्तिः ध्वनेः उपलक्षणम् आचार्यः कथयति कस्यचित् ध्वनिभेदस्य सातु स्यात् उपलक्षणम्। अर्थात् ध्वनेः प्रभेदानां मध्ये कश्चित् प्रभेदस्य उपलक्षणं भक्तिः सम्भवति। यथा काकवन्तो देवदत्तस्य गृहम् इत्यस्य अर्थः भवति उपलक्षणम् इति। अनन्तरम् अनिर्वचनीयतावादीनां मतस्य अन्तर्भावः आचार्यः अतिशयोक्त्यां करोति, कथयति ब्रह्मपि अनिर्वचनीयम् एव वर्तते, अर्थात् ध्वनिः अपि अनिर्वचनीयम्। अनेन आचार्यानन्दवर्धनः काव्यस्य आत्मस्वरूपं ध्वनितत्त्वं प्रतिपादितं। तथा च वक्तुं शक्यते यस्य आत्मा ध्वनिः, ध्वनि आत्मा रसः, रसस्य आत्मा चमत्कारः, अर्थात् यस्मिन् रसे चमत्कार विश्रान्ति प्राधान्यं व्यपदेशा भवन्ति इति न्यायेन स च ध्वनिः काव्यस्य आत्मा भवति इति उक्त्वा विरमामि।